हविरावर्जितं होतस्त्वया विधिवदग्निषु वृष्टिर्भवति सस्यानाम् अवग्रहविशोषिणाम् इति पदच्छेदम्। हविः आवर्जितं होतः त्वया विधिवत् अग्निषु वृष्टिः भवति सस्यानाम् अवग्रहविशोषिणाम्। अस्तु, अत्र होतः इति सम्बोधनं। महाराजः दिलीपः महर्षिणा वसिष्ठेन कुशलप्रश्ने कृते उत्तराणि अनुवर्तयन् आह अत्र। हे होतः, हे महर्षे, यः अग्नौ हविं ददाति सततम् इत्यर्थः। सततम् अग्निहोत्रादिकर्मानुष्ठानपरः होतः त्वया आवर्जितं हविः। आवर्जितं हविः आवर्जितं हविः नाम आज्यादिकम् अग्नौ दीयमान आव्यादिकं हविः इति उच्यते। हविः होमद्रव्यम् इत्यर्थः। हविः आवर्जितं। हविः केन आवर्जितं? त्वया आवर्जितं। महर्षे त्वया आवर्जितं हविः कुत्र आवर्जितम्? अग्निषु। गार्हपत्याग्निः, आहवनीयाग्निः, दक्षिणाग्निः इति अग्नित्रयमस्ति। तदनन्तरं होमाग्नेयः विद्यन्ते, यथा यज्ञाग्नेयः विद्यन्ते। यागशालायाम् आश्रमे सोमयागादि यज्ञः अनुष्ठीयन्ते इति कृत्वा तत्र अग्निषु इति अत्र बहुवचनं। विधिवत् यथा श्रुति इत्यर्थः। वेदविधिवत् इत्यर्थः। वेदविधिवत् अग्निषु आवर्जितं हविः। केन आवर्जितं? त्वया महर्षिणा, वसिष्ठमहर्षिणा आवर्जितं। त्वया अग्निषु विधिवत् हविः आवर्जितं वर्तते। वर्तते इत्यतः अध्याहतः। वर्तते। तेन किं भवति? तेन वृष्टिः भवति। नो चेत् वृष्टिः न स्यात्। तेन वृष्टिः भवति। काले वर्षति पर्जन्यः इति। काले वर्षति पर्जन्यः सुभिक्षं प्रवर्तते। मम राज्ये तु सुभिक्षं प्रवर्तते। प्रजाः सन्तुष्टाः भवन्ति। समृद्धिः अस्ति। तस्य कारणभूतः त्वम्। अहं न। मम राज्यपालनशैल्या राज्यपालनसामर्थ्येन धर्ममाघात् अच्युतेन मया तत्र किमपि न भवति, परन्तु त्वया एव हे महर्षे, त्वया एव विधिवत् अग्निषु हविः आवर्जितं। तेन वृष्टिः काले भवति। वृष्टिः कस्य वृष्टिः? सस्यानां वृष्टिः। कीदृशसस्यानाम्? अवग्रहविशोषिणां सस्यानाम् इति वदति। अवग्रहो नाम अनावृष्टिः। अवग्रहः अवग्राहः अवग्रहः समानार्थको। अनावृष्टिरित्यर्थः। वृष्टेः अभावः इत्यर्थः। वृष्टेः अभावः। यदा वृष्टि काले न वर्षेत् तदा सस्यानि न वर्धन्ते। सस्यानि क्षेत्रे स्थितानि सस्यानि सर्वाण्यपि शोषितानि भवन्ति। शोषितानि शुष्कानि भवन्ति इति कृत्वा अवग्रहविशोषिणां निदाघे ग्रीष्मकाले औष्ण्याधिक्यात् सस्यानि न वर्धन्ते। तदनन्तरं तत्समनन्तरं ग्रीष्मात्यये वर्षाकाले पर्जन्याः वर्षन्ति इति कृत्वा अवग्रहविशोषिणाम् अनावृष्टिविशोषिणाम् उज्जीवनार्थं पुनरुज्जीवनार्थं सस्यानां पुनरुज्जीवनार्थं किमपेक्षते? वृष्टिः अपेक्षते। वृष्टिः भवति। वृष्टिः अवग्रहविशोषिणां सस्यानां वृष्टिः भवति। हेतुः त्वया विधिवत् अग्निषु हविः आवर्जितम्। इदानीं वयं सञ्जीविनी व्याख्यां पठामः। हे होतः, त्वया विधिवत् अग्निषु आवर्जितं प्रक्षिप्तम्। आवर्जितं नाम प्रक्षिप्तं, दत्तम् इत्यर्थः, भूतम् इत्यर्थः। प्रक्षिप्तं हविः आज्यादिकं कर्तृ। आज्यादिकं कर्तृ। कर्तृ नाम अस्मिन् वाक्ये कर्तृपदम् एतदस्ति इत्यर्थः। त्वया विधिवत् आवर्जितं प्रक्षिप्तं हविः अवग्रहः वर्षप्रतिबन्धः। अवेग्रहो वर्षप्रतिबन्धे इत्यान्यप्रत्ययः।
ग्रहः इति अणि प्रत्ययः ग्रहधातुः वृष्टिर्वर्षं तद्विघाते अवग्राह अवग्रहौ समौ इत्यमरः तेन विशोषिणां विशुष्यतां सस्यानां वृष्टिर्भवति वृष्टिरूपेण सस्यानि उपजीवयति इति भावः अत्र मनुः अग्नौ दत्ताहुतिः सम्यक् आदित्यमुपतिष्ठते आदित्यात् जायते वृष्टिः वृष्टेः अन्नं ततः प्रजाः इति अत्र अस्माभिः वक्तव्यं सहस्रगुणम् उत्सृष्टुम् आदत्ते हि रसं रविः इति पूर्वमेव अस्मिन्नेव रघुवंशे प्रथमसर्गे एव दिलीपः षष्ठांशभोगी षष्ठांशभाक् कालिदासः वदति करम् आददाति किमर्थं करम् आददाति प्रजानां सुभिक्षार्थमेव सः करम् आददाति कथमिव सूर्य इव यथा सूर्यः रविः सहस्रगुणं रसम् आदत्ते समुद्रात् रसं नाम जलम् उदकम् आदत्ते उदकं गृह्णाति आगृह्य किं करोति सः सहस्रगुणम् उत्स्रष्टुम् आदत्ते हि रसं रविः इति अस्माभिः पूर्वमेव पठितमासीत् वृष्टिरूपेण सस्यानि उपजीवयति भावः अत्र मनुः आदित्याज्जायते वृष्टिः वृष्टेः अन्नं ततः प्रजाः अस्तु तत्र वल्लभदेवस्य हविरावर्जितं होतस्त्वया विधिवदग्निषु वृष्टिर्भवति सस्यानाम् अवग्रहविशोषिणां हे पुरोधः पुरोधः नाम पुरोहितः इत्यर्थः त्वया वह्निषु होतव्यम् अन्नं विधानेन क्षिप्तं सत् सस्यानां वर्षतया सम्पद्यते यदुक्तम् अग्नौ प्रास्ताहुतिः सम्यक् आदित्यादि वर्षप्रतिबन्धेन विशुष्यन्ति ये तेषां सस्यः इत्यपि अस्ति इति कृत्वा वल्लभदेवेन ये इति अत्र पुल्लिङ्गशब्दः प्रयुक्तः वर्षप्रतिबन्धेन विशुष्यन्ति ये सस्याः तेषां वृष्टिः भवति अत्र वल्लभदेवेन किम् उक्तं त्वया वह्निषु होतव्यम् अन्नम् इत्युक्तम् मल्लिनाथ आज्यम् इति वदति आज्यमपि आहुतिरूपेण आज्यमपि दीयते आहुतिरूपेण हविरन्नमपि दीयते यदा अन्नं दीयते हविरिति वदामः हविः इति वदामः त्वया वह्निषु होतव्यम् अन्नं विधानेन क्षिप्तं विधानेन नाम विधिवत् यथा श्रुतौ अभिहितमस्ति तादृशमेव तस्मात् अच्युतप्रकारेण अक्षतप्रकारेण विधानेन क्षिप्तं सत् सस्यानां वर्षतया सम्पद्यते यदुक्तम् अग्नौ प्रास्त प्र उपसर्गपूर्वक अस् धातोः प्रास्त आहुति कृतान्त प्रास्ताहुतिः सम्यक् इत्यादि हविरावर्जितं होतस्त्वया विधिवदग्निषु वृष्टिर्भवति सस्यानाम् अवग्रहविशोषिणा